यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय सम्भवा वसुदे वसुतन् देवं कांसचाणोरमर्दनं देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुं कृष्णो वन्दे जगद्गुरुं जगद जय श्रीकृष्ण ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ दशमोध्याय श्री भगवाच भूय एव महाबाहो शृणु मे परम वच ये हम प्रीय वक्षा नमे काम्य न मे विदुश्रुरगणा प्रवन्न अहमादिर्हि देवानां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्तेषु सर्वपापैः प्रमुच्यते बुद्धिर्जानमसम्मोहः क्षमा समः सुखं दुःखं भावो भावो भयंचा भयमे वचा अहिंसा समता तुष्टिस्तपो दाने यशो यशः भवन्ति भावा भूतानां मत्तये वपृथग विधाः महर्षय सप्तपूर्वे चत्वारो मनवस्तथा

इति मत्वा भजन्ते माम् बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणाबोधयन्तः परस्परम् कथयन्तश्च मा नित्यन्तुष्यन्ति च रमन्ति च तेषाम् सततयुक्तानाम् भजताम् प्रीतिपूर्वकम् ददामि बुद्धियोगन्तै येन मामुपयान्ति ते तेषामेवानुकम्पार्थमहमज्ञानजन्तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परम् ब्रह्म परं धाम पवित्रं परमं भवान् पुरोशं सा स्वतन् दिप्यमादिदेवमजं विवम आहुस्वाम ऋषय सर्वे देवर्षि नारदस्तथा असितो देव लोभ्यास स्वयं चैव प्रवेसिमे सर्वमे तादृतम मन्ये केशव न भगवन् ते भगवन्व्यक्तिं विदुर्देवान दानवाः स्वयमेवात्मनात्मानौ वेत्थत्वम् पुरुषोत्तम भूतेश देव देवजगत्पते वक्तुमर्हस्य शेषेण दिव्यायात्मविभूतयः या विर विभूति विर लोका निमास्तम व्यापतिष्ठसि कथं विद्या मह योगं स्वाम सदा परिचिन्तयन् केशुकेषु चभावेषु चिन्त्योसि भगवन् मया विष्टरेण आत्मनो योगं विभोते च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः पुरुःश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहौ विष्णुर्ज्योतिषाम् रविरंशु मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी वेदानाम सामवेदोस्मि देवानामस्मि वाशवः इंद्रियाणाम मनश्चास्मि भूतानामस्मि चेतना रुद्राणाम संकरश्चास्मि वित्तेशो यक्ष रक्षसाम वसुनाम पावकश्चास्मि पुरोदशाञ्च मुख्यं माहु विद्धि पार्थ बृहस्वतिं सेनानी नामहं स्कन्द सरसामस्मि सागरः महर्षीणाम् ऋगुरहंगिरामस्मि एकमक्षरं अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चयेश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतङ्गजेन्द्राणां नराणां च नराधिपम् आयुधा नामहं वज्रन्धेनूनामस्मि कामधु प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वाशुकिः अनन्तश्चास्मि नागानां वरुणो पितॄणामर्यमा चास्मि यमः संयमतामहम्

सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्याविद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वस्वासिकस्य च अहमेवाक्षयः कालो दाताहं विश्वतोमुखः मृत्युः सर्वहरः साहमुद्भवः स भविष्यताम् कीर्तिश्रीर्वाक्स नारीणां स्मृतिर्मेधाधृतिक्षमा बृहत्साम तथा गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहमृतोणाम् कुसुमाकरः दूतंचलताेजस्तेजस्वीनाहम जम व्यवसायस् सम सत्वतामहम वृषणना वासुदेवस्डवाना धनजय मुनीनाह व्यास कवीना मुश न कवि दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनञ्चैवास्मि गुह्यानाम् जानन् जानवतामहम् यत्सापि सर्वभूतानाम् बीजन्तदहमर्जुन न तदस्ति विना यत्स्यान्मया नान्तोऽस्ति मम दिव्याना विभूतीनां परन्तप येषतु सतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्वं श्रीमधुर्जितमेव वा तत्तदेवा वगच्छत्वं मम तेजोऽसम्भवम् अथवा बहुनैते न किंजाते न तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांसे न जगत् ओम तत्सदिति श्रीमद् भगवद् गीतासु उपनिषत्सु ब्रह्म विद्यायां योग विभूतियोगो नाम दशमोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगेशं सच्चिदानन्दौ वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णौ वन्दे जगद्गुरुं कृष्णौ वन्दे जगद्गुरुं जय श्रीकृष्ण गुरुचरण सरोजर ज मुकुरु सुधारी वरनौ रघुवर विमल जसु जोदाय तनु जानिके सुमिरौ पवन कुमार बलबुधि विद्या देहु मोहि हरं कलेश विकार जय हनुमान ज्ञान सागर जय कपि सती मुलोकौजागर रामदूत अतुलित बलधामा अंजनी पुत्र पवन सुदनामा महावीर विक्रम बजरंगी मति निवार सुमति के सङ्गी कञ्चन परन विराज सुबेसा कानन कुण्डल कुञ्चित केसा हाथ वज्र औ ध्वजा विराजे कान्धे मूज जने उसाजे शङ्कर सुवन केसरी नन्दन तेज प्रताप महा जगवन्दन विद्यावान पुनीयति चातुर राम काज करिवे को आतुर प्रभु चरित्र सुनिवे रसिया राम लखन सीता बसिया सूक्ष्म रूप सि दिखावा विकट रूप धरि लंक भीम रूप धरि असुर संहारे के काज सवारे लाय सजीवन लखन जियाए श्री रघुबीर हर शिर लाए रघुपति की बहुत बड़ाई तुम मम प्रिय भरतै सम भाई सहस बदन भा सहसुमो जगाव अस कहि श्रीपति कंठ लगाव सनकादिक ब्रह्मादि मुनीसा नारद सारद सहित अहिसा जम कुबेर दिक्पाल पाल ते कवि को विै सके कै कहाते तुम उपकार की नाराम मिला पद दीना तुम्हारो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन पर भानु ली लोता मधुर फल जानू प्रभु मुद्रिका मेली मुखमानी जल दिरांग गए अचरज नाही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे ते, ते राम दुआरे तुम रखवारे हो तन आज्ञा बिनु पैसारे सब सुख है तुम्हारी सरना तुम तुम्हार रक्षक का को डरना आपन तेज संभारो आप तीनों लोग हाकते कांपे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुन सब पीरा जपत निरंतर हनुमत वीरा संकट ते हनुमान छुड़ावे मन क्रम वचन ध्यान जो लावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोयला सोय अमित जीवन फल पावे चारों जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदार हो रघुपति के दासा तुम्हारे भजन राम को पावे जन्म जनम के दुख अन्तकाल रघु पुर जाई जहाँ जनम हरि भक्त कहाई और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल वीरा जय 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 हनुमान गोसाई कृपा करहु गुरुदेव सत बार पाठ कर कोई छू कही बंदी महासुख होई जो यह पढ़े हनुमान चलीसा होय सिद्धि साखी गौरी सा तुलसीदास सदा हरि चेरा की जय नाथ हृदय महडेरा पवन तनय संकट हरना मंगल मूरति रूप राम लखन सीता सहित हृदय बसहु सुर भूप सियावर रामचंद्र की जय पवन सुत हनुमान की जय उमा पति महादेव की जय